दशकं 72 कंसोधनारदगिराव्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेन महिनोदहिनाथशायिन् अक्रूरयेष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाक्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारम् अतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्पृक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गं भूय क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिम् अन्वयासीत् तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रथात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिपदोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहं निनेध नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।